हरि ओम। राधा माधव आदर्श संस्कृत महाविद्यालयस्य यूट्यूब व्याख्याने भवतां सर्वेषां स्वागतम्। वयं पूर्वोत्तर भारते अद्य धन्यधन्याः अस्माभिः सह प्राचीन विद्वद्भिः सह एकादश नवीनाः विद्वांसः विभिन्न शास्त्रचणाः तलस्पर्शिनः समागताः सन्ति। मन्याः अस्माकं योजनानुसारेण सर्वेषां शास्त्राणां सामान्य ज्ञानार्थम् एव अयं कार्यक्रमः अस्माभिः सज्जीकृतः। अस्मिन् क्रमे अद्य योगशास्त्रस्य सप्तमं व्याख्यानं भवति, यत्र योगदर्शनस्य षड्विंशतिसूत्रात् प्रारभ्य 31 सूत्रं यावत् व्याख्यानं भविष्यति। तत्र भवताम् उपकाराय स्यात् नास्त्यत्र सन्देहस्य अवसरः। शास्त्रश्रवणेन लाभः, शास्त्रार्थबोधेन लाभः, पुनश्च तस्य परिशीलनेन लाभः। अदितिबोधाचरणप्रचारणे इति नैषधकारस्य वचनं भवन्तः जानन्ति एव। केवलं श्रवणेनापि लाभः अस्ति इति धिया भवन्तः सर्वे आगच्छन्तु, शृण्वन्तु, अस्मान् प्रोत्साहयन्तु तथा संस्कृतमातुः एव विश्व परिवारे संस्थापयितुं भवन्तः सर्वे सहायकाः भवन्तु। इदानीम् अहम् अनुरुन्धे अस्माकं मन्याः रघुमहोदयाः एव योगसूत्रसमाधिपादस्य षड्विंशतिसूत्रात् व्याख्यानं करिष्यन्ति। आचार्यः रघु। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। श्रीगुरुभ्यो नमः। उपस्थितेभ्यः सर्वेभ्यः मम नमस्काराः। गतकक्ष्यातः अस्माभिः ईश्वरस्वरूपविषये विचारः आरब्धः अस्ति। क्लेशकर्म विपाकाशयैः अपरामृष्टः पुरुषविशेषः ईश्वरः इति ईश्वरस्य स्वरूपम् अभिहितम्। ततः पश्चात् तत्र निरतिशयं सर्वज्ञबीजम् इति च निरूपणं जातम्। इतः परं सः ईश्वरः पूर्वेषाम् आचार्याणाम् अपि गुरुः इति निरूप्यते। स पूर्वेषाम् अपि गुरुः कालेन अनवच्छेदात् इति। अस्माकं पूर्वे ये आचार्याः सन्ति व्यासादयः, ते सर्वेपि आचार्याः कस्मिंश्चित् काले उत्पन्नाः। इदानीम् उदाहरणार्थं द्वापरयुगे कश्चिदाचार्यः आसीत्, त्रेतायुगे कश्चिदाचार्यः आसीत्, तथा च सर्वेपि कस्मिंश्चित् काले उत्पन्नाः सन्ति। परन्तु ईश्वरः नित्यः नित्यः इति कृत्वा न कस्मिंश्चिदपि काले उत्पन्नः। अतः अयं कालेन अनवच्छिन्नः इति कथ्यते। अतः तथा च सर्वेपि व्यासादयः महर्षयः कालेन अवच्छिन्नाः, कालेन परिच्छिन्नाः, कस्मिंश्चित् काले उत्पन्नाः। ईश्वरस्तु कालेन अपरिच्छिन्नः इति अर्थः सिद्ध्यति। एतादृशः कालेन अपरिच्छिन्नः ईश्वरः कालेन अपरिच्छेदात् एव सर्वेषां पूर्वेषाम् आचार्याणाम् अपि गुरुः भवति। हिरण्यगर्भः आदिमः योगस्य वक्ता इति योगशास्त्रे प्रसिद्धि। तस्य हिरण्यगर्भस्य अपि आचार्यः भवति अथवा गुरुः भवति ईश्वरः। तत्र गत दिवसे प्रायः चर्चा चलति स्म, कथं ऋषीणां कृते वेदः दृष्टिगोचरताम् आयाति इति। तत्र इदं सूत्रं बहु उपकारी भवति। प्रसिद्धं वाक्यं वर्तते, श्रुतिवाक्यं वर्तते, यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै तमहदेवम् आत्मबुद्धिप्रकाशं मुमुक्षुर्वै शरणमहं प्रपद्ये इति। यो ब्रह्माणं विदधाति पूर्वं, ब्रह्मशब्दः अत्र पुल्लिङ्गे प्रयुक्तः, अतः हिरण्यगर्भः विवक्षितः।
यो ब्रह्माणं विदधाति पूर्वं सृष्टेः पूर्वकाले यः ब्रह्माणं हिरण्यगर्भाख्यं ब्रह्माणम् उत्पादयति यो वै वेदांश्च प्रहिणोति तस्मै तस्मै वेदान् प्रयच्छति तमहदेवम् आत्मबुद्धि प्रकाशं मुमुक्षुर्वै शरणमहं प्रपद्ये। तथा च अवगम्यते हिरण्यगर्भं प्रत्यपि वेदं बोधयति ईश्वरः इति। एतन्मतानुसारेण यदा सृष्टिः जायते तदानीं पूर्वकल्पे विद्यमान सजातीयम् एव वेदम् अस्मिन् कल्पे ईश्वरः वदति इति स्वीकर्तव्यम्। नैयायिकाः अपि एवमेव वदन्ति, वेदान्तिनः अपि एवमेव वदन्ति। परन्तु मीमांसकानाम् अत्र कश्चित् अभिप्रायविशेषः वर्तते। मीमांसकाः तावत् जगतः विनाशं नैव अभिमन्यन्ते। ते वदन्ति लोकस्य आत्यन्तिको नाशः वैदिकानां न सम्मतः महतां वेदमार्गाणां स्रोतो भङ्गः प्रसङ्गतः इति। वेदमार्गाणां विनाशः स्यात्, अतः प्रपञ्चस्य आत्यन्तिकः विनाशः इति नैव अभ्युपगम्यते। तत्र इदानीं यद् वेदाध्ययनं तत् गुरुबद्धेन पूर्वकम् इति दृष्टम्। अतः यद्यत् संदिग्धं वेदाध्ययनं वर्तते तत्सर्वम् अपि गुरुबद्धेन पूर्वकम् एव इति ते वदन्ति। एवम् अनुमानप्रयोगं कुर्वन्ति वेदाध्ययनं सर्वं गुरुबद्धेन पूर्वकं वेदाध्ययन सामान्यात् अधुनाध्ययनं यथा इति। तथा च अत्र योगशास्त्रे तु ईश्वरः उत्पादयति, ईश्वरः वेदं प्रयच्छति इति स्वीकर्तव्यम्। वेदान्ते न्यायशास्त्रे च समाना प्रक्रिया, ईषद्वैलक्षण्यं स्यात् परन्तु प्रक्रिया तु समाना वर्तते। परन्तु मीमांसकानां मते वैलक्षण्यं वर्तते। इदं सर्वं मनसि स्थापनीयं। तथा च सूत्रार्थ सिद्ध्यति एषः ईश्वरः क्लेशादिभिः असंस्पृष्टः पूर्वेषाम् आचार्याणाम् अपि गुरुः इति। पश्यन्तु, स पूर्वेषामपि गुरुः कालेन अनवच्छेदात् इति। इतः परम् ईश्वरस्य वाचकं वदन्ति मुनयः, पतञ्जलि मुनयः, तस्य वाचकः प्रणवः इति। ईश्वरस्य निरूपणं जातम्। ईश्वरवाचकः कः इत्युक्ते ईश्वरस्य वाचकः प्रणवः ओंकारः इति अर्थः। प्रणवः ईश्वरस्य अत्यन्तं नेदिष्टं नाम, नेदिष्टं समीपवर्ति नाम। ईश्वरः इति वा परमात्मा इति वा इदं सर्वं पदं सापेक्षं वर्तते, अन्यत् किञ्चित् अपेक्षते। ईश्वरः इति वक्तव्यं चेत् ईशितव्यः कश्चित् अपेक्षितः। तथा च अन्यानि सर्वाणि अपि सापेक्षानि भवन्ति। परन्तु अयं प्रणवः यः वर्तते सः अत्यन्तं समीपवर्ति नाम। अतः उच्यते तस्य ईश्वरस्य वाचकः प्रणवः। वाच्यः भवति ईश्वरः, वाचकः भवति प्रणवः ओंकारः। एतत् एवं सूत्रार्थः सिद्धः, तस्य वाचकः प्रणवः इति। अग्रे उच्यते तज्जपस्तदर्थभावनम्। अस्मिन् सूत्रे ईश्वरस्य प्रणिधानं निरूप्यते। तज्जपः तदर्थभावनम्। तज्जपः इत्यस्य प्रणवस्य जपः इत्यर्थः। ओम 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 इति प्रणवस्य ओंकारस्य निरन्तररूपेण जपः कर्तव्यः। यदा जपः क्रियते तदानीं किं कर्तव्यं? तदर्थभावनम्। ओंकारस्य अर्थः ईश्वरः इति निरूपितं। तस्य ओंकारार्थस्य ईश्वरस्य भावनं कर्तव्यं, चिन्तनं कर्तव्यं। तज्जपः तदर्थभावनम्। प्रणवस्य जपः कर्तव्यः, प्रणव शब्दार्थस्य ईश्वरस्य भावनं चिन्तनं कर्तव्यं। यदा एवं ईश्वरस्य चिन्तनं कुर्वन्तः ओंकारस्य जपं कुर्मः तदानीं
चित्तम् एकाग्रं भवति। अस्माकम् इदानीं तत्रैव गमनम् अपेक्षितमस्ति। चित्तस्य एकाग्रता प्राप्तिः एव अपेक्षिता। यदा ओङ्कार जपपूर्वकं प्रणव ईश्वरस्य ध्यानं क्रियते तदानीं चित्तम् एकाग्रावस्थां प्राप्नोति। तत्र प्रसिद्धः श्लोकः वर्तते, स्वाध्यायाद् योगमासीत योगात् स्वाध्यायमास आसनेत् स्वाध्याय योग संपत्त्या परमात्मा प्रकाशते। स्वाध्यायः इति शब्दस्यापि अत्र विशिष्टः अर्थः वर्तते। स्वाध्यायः इति श्रवणेन मीमांसा शास्त्रे अध्ययनम् उच्यते, नाम वेदाध्ययनम् उच्यते। परन्तु अत्र स्वाध्यायः नाम ईश्वर जपः अथवा प्रणव जपः अथवा मोक्षशास्त्र अध्ययनं विवक्षितम्। एवं यदा स्वाध्यायः क्रियते योगश्च क्रियते तदानीं परमात्मा प्रकाशते। यदा ईश्वरस्य प्रणिधानं क्रियते तदा किं फलं सेत्स्यति इति अग्रिमेण सूत्रेण निरूपयन्ति। ततः प्रत्यक्चेतनाधिगमोऽप्यन्तराभावश्च। यदा ईश्वर प्रणिधानं क्रियते तदानीं प्रत्यक्चेतनाधिगमः भवति, अन्तरायाभावश्च भवति। प्रत्यक्चेतनाधिगमः इत्यत्र प्रत्यक् इति शब्दः प्रयुक्तः अस्ति। तस्य अर्थः एवं वर्तते, प्रतीपं विपरीतम् अंचति जानाति इति प्रत्यक् आत्मा इत्यर्थः। अत्र अंच गतौ इति धातुः वर्तते। गत्यर्थक धातूनां ज्ञानार्थकत्वम् इति कश्चित् नियमः। तन्नियमानुसारेण अन्तः विद्यमानं सर्वं जानाति अथवा अन्तः गच्छति कः? आत्मा। अतः प्रत्यक इत्यनेन जीवात्मा विवक्षितः। प्रत्यक्चेतनं प्रत्यग इति भवति। प्रत्यक अर्ध दोनों प्रत्यक प्रत्यग उभयमपि भवितुमर्हति। प्रत्यक्चेतन अधिगमः। प्रत्यक्चेतन अधिगमः नाम इदानीम् एतत् शास्त्रानुसारेण जीवः पुरुषशब्देन अभिधीयते। सः पुरुषः अन्यः, मन आदिकम् अन्यत्। प्राक्तनपाठे उक्तमस्ति, एतयोः परस्परम् अध्यासः जातः अस्ति। अध्यासं विना केवलस्य पुरुषस्य अवगमः भवेत्, तदानीमेव समाधिसिद्धिः भवति। तदर्थं किम् अपेक्षितं? समाधिसिद्ध्यर्थं किम् अपेक्षितं? केवलः पुरुषः अन्यः, तदपेक्षया प्रकृतिः अन्या इति अवगन्तव्यम्। सः अवगमः ईश्वरस्य प्रणिधानेन सिद्ध्यति। अत्र कश्चन विचारः शास्त्रकारैः कृतः अस्ति। यदि कस्यचित् शास्त्रस्य पठनं क्रियते तर्हि तस्य शास्त्रस्य अवगमः जायते इति दृष्टम्। यथा गान्धर्वशास्त्रस्य अभ्यासः क्रियते तदा षड्जादि साक्षात्कारः एव जायते, न तु अन्यस्य कस्यचित् साक्षात्कारः वा अवबोधो वा। एवमेव ईश्वरस्य प्रणिधाने कृते सति कथम् आत्मनः साक्षात्कारः भवति, आत्मनः अवगमः भवति इति तत्र उच्यते। यदा ईश्वरस्य प्रणिधानं क्रियते तदा चित्तस्य एकाग्रता प्राप्तिः भवति, ईश्वर अनुग्रहश्च भवति। ततः उत्तरं चेतनस्य पुरुषस्य अवगमः जायते। अतः अत्र न कश्चित् विरोधः। एवं प्रथमः अंशः सिद्धः। ततः प्रत्यक्चेतन अधिगमः इति। अनन्तरम् अन्तरायाभावश्च। अन्तरायाः अग्रिमेण सूत्रेण निरूप्यन्ते, व्याधिः स्त्यानम् इत्यादि रूपेण। तेषां सर्वेषाम् अन्तरायाणाम् अभावः सिद्ध्यति। तथा च अस्मिन् पाठे ईश्वरः पूर्वेषाम् अपि आचार्याणां गुरुः, तस्य वाचकः प्रणवः भवति। अनन्तरम् ईश्वरस्य प्रणिधानं कीदृशम् इति अवलोकितं। तद् अवलोक्य तस्य फलं, प्रणिधानस्य फलं च अवगतं। प्रत्यक्चेतनाधिगमः अपि अन्तराभावश्च इति। एवम् अद्य
व्याख्यानं कृत्वा अहं विरमामि। धन्यवादः।